गेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय सुद्धाय दिगम्बराय तस्मै नकाराय न व शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रमदनादमय मन्दारपुष्पा बहु पुष्पा तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जभृङ्ग सूर्याय दक्षत्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै सिकारायण वसिष्ठकुम्भोद्भवगौतमादिमुनेन्द्र सेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाजाधराय पिनाकहसाय नमः शिवाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय इदं पुण्यं यः पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते श्रीशिवपञ्चाक्षरीस्तोत्रम्